श्रीकृष्णकृतं दुर्गास्तोत्रम्। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा च विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्ययामि माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा च विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्ययामि माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च। तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी। त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा। सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला। सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी। सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्ययामि माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च। निन्दा त्वमसतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी। त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा। सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला। सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी। सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वमसतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी। त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा। सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला। सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी। सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं। दुर्गाया दुर्गनाशनम्। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा। सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला। सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी। सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनम्। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी। त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा। सर्वस्वरूपा सर्वेशा। सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा च विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्ययामि माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। त्वमेव सर्वजननी मूलप्रकृतिरीश्वरी। त्वमेवाद्या सृष्टिविधौ स्वेच्छया त्रिगुणात्मिका। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। परब्रह्मस्वरूपा त्वं सत्या नित्या सनातनी। तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा। सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा। सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया। सर्वज्ञा सर्वतो भद्रा सर्वमङ्गलमङ्गला। सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी। सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया। क्षुच्छान्तिः शान्तिरीशा च कान्तिः सृष्टिश्च शाश्वती। श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा। सतां सम्पत्स्वरूपा च विपत्तिरसतामिह। प्रीतिरूपा पुण्यवतां पापिनां कलहङ्करा। शाश्वतकर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यः स्वपदो दात्री। धातुर्धात्री कृपामयी। हिताय सर्वदेवानां सर्वासुरविनाशिनी। योगनिद्रा योगरूपा योगदात्री च योगिनां। सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिनी। ब्रह्माणी माहेश्वरी त्वं च विष्णुमाया च वैष्णवी। भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे। सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सतां सदा। महायुद्धे महामारी दुष्टसंहाररूपिणी। रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा। ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां। मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां। राज्ञां प्रतापरूपा च विशां वाणिज्यरूपिणी। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्ययामि माया त्वं यया सम्मोहितं जगत्। यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं। पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। इति श्रीकृष्णकृतं दुर्गास्तोत्रं सम्पूर्णम्।